श्रीमद्रामायणे आदिकाव्ये किष्किन्धाकाण्डे 14 सर्गः। सर्वे ते त्वरितं गत्वा किष्किन्धां वालिनः पुरीं वृक्षैरात्मानमावृत्य व्यतिष्ठन् गहने वने। विसार्य सर्वतो दृष्टिं कानने काननप्रियः सुग्रीवो विपुलग्रीवः क्रोधमाहारयद्भृशम्। ततस्तु निनदं घोरं कृत्वा युद्धाय चाह्वयत् परिवारैः परिवृतः नादैर्भिन्दन्निवाम्बरम्। गर्जन्निव महामेघः वायुवेगपुरस्कृतः। अथ बालार्कसदृशः द्रुप्तसिंहगतिस्तदा दृष्ट्वा रामं क्रियादक्षं सुग्रीवो वाक्यमब्रवीत्। हरिवागुरया व्याप्तां तप्तकाञ्चनतोरणां प्राप्ताः स्म ध्वजयन्त्राढ्यां किष्किन्धां वालिनः पुरीम्। प्रतिज्ञाया कृता वीरा त्वया वालिवधे पुरा सफलां कुरुतां क्षिप्रं लतां काल इवागतः। एवमुक्तस्तु धर्मात्मा सुग्रीवेण स राघवः तमेवोवाच वचनं सुग्रीवं शत्रुसूदनः। कृताभिज्ञानचिह्नस्त्वं अनया गजसाह्वया लक्ष्मणेन समुत्पाट्य यैषा कण्ठे कृता तव। शोभसेऽप्यधिकं वीरा लतया कण्ठसक्तया विपरीत इवाकाशे सूर्यो नक्षत्रमालया। अद्य वालिसमुत्थं ते भयं वैरं च वानरा एकेनाहं प्रमोक्ष्यामि बाणमोक्षेण संयुगे। मम दर्शय सुग्रीव वैरिणं भ्रातृरूपिणं वाली विनिहतो यावत् वने पांशुषु चेष्टते। यदि दृष्टिपथं प्राप्तः जीवन् स विनिवर्तते ततो दोषेण मागच्छेत् सद्यो गर्हेच्च मां भवान्। प्रत्यक्षं सप्तते सालाः मया बाणेन दारिताः ततो वेत्सि बलेनाद्य वालिनं निहतं रणे। अनृतं नोक्तपूर्वं मे वीर कृच्छ्रेऽपि तिष्ठता धर्मलोभपरीतेन न च वक्ष्ये कथञ्चन।
सफलाञ्च करिष्यामि प्रतिज्ञां जहि सम्भ्रमम् प्रसूतं कलमक्षेत्रं वर्षेणेव शतक्रतुः तदाह्वाननिमित्तं च वालिनो हेममालिनः सुग्रीव कुरु तं शब्दं निष्पतेद्येन वानरः जितकासी बलश्लाघी त्वया चाधर्षितः पुरात् निष्पतिष्यत्यसङ्गेन वाली सप्रियसंयुगः रिपूणां धर्षितं श्रुत्वा मर्षयन्ति न संयुगे जानन्तस्तु स्वकं वीर्यं स्त्रीसमक्षं विशेषतः स तु रामवचः श्रुत्वा सुग्रीवो हेमपिङ्गलः ननर्द क्रूरनादेन विनिर्भिन्दन्निवाम्बरम् तत्र शब्देन वित्रस्ताः गावो यान्ति हतप्रभाः राजदोषपरामृष्टाः कुलस्त्रिय इवाकुलाः द्रवन्ति च मृगाः शीघ्रम् भग्ना इव रणे हयाः पतन्ति च खगा भूमौ क्षीणपुण्या इव ग्रहाः ततः सजीमूतकृतप्रणादः नादं ह्यमुञ्च्यत्वरया प्रतीतः सूर्यात्मजः शौर्यविवृद्धतेजाः सरित्पतिर्वानिलचञ्चलोर्मिः इति आर्षे श्रीमद् रामायणे वाल्मीकीये आदिकाव्ये किष्किन्धाकाण्डे 14 सर्गः।